ततः परं प्रतिवर्षं संस्कृतोत्सवे विदुषां सन्मानकार्यक्रमः भवति। तस्य विधिः प्रारभते। अहं माननीयान् महामहिम राज्यपाल महोदयान् अपि च मंचस्थान् महानुभावान् प्रार्थये ते अस्य वर्षस्य गतवर्षस्य च ये पुरस्काराः सन्ति तेषां ते वितरणं कुर्वन्तु। सर्वप्रथमं साहित्य गौरव पुरस्कारेण विभूषिताः सन्ति डॉक्टर गौतम भाई पटेल महोदयाः। गतवर्षस्य साहित्य गौरव पुरस्कारः तेभ्यः प्रदीयते। तेभ्यः स्मृतिचिह्नेन सम्मानपत्रेण उत्तरीय वस्त्र प्रदानेन धनादेशपत्रेण च तेषां स्वागतं मान्याः महामहिमशालिनः राज्यपालाः कुर्वन्ति। वयं तालिकानादेन तेषां सम्मानं कुर्मः। गुजराते एव न अपितु भारते ते संस्कृतक्षेत्रे अहर्निशं सेवामहे इति सूत्रं गृहीत्वा कार्यं कुर्वन्तः सन्ति। संस्कृत साहित्य अकादमी तेभ्यः महानुभावेभ्यः पुरस्कारं प्रदाय धन्यताम् अनुभवति। इतः परं साहित्य गौरव पुरस्कारानन्तरं वेदशास्त्र पारंगत संस्कृत पंडित सम्मानं भवति। तत्र सर्वप्रथमं डॉक्टर राजेंद्र प्रसाद शुक्ल महोदयः। तेषां सम्मानं क्रियते महामहिमशालिभिः राज्यपाल महोदयैः। एते महानुभावाः 35 वर्षेभ्यः संस्कृत सेवां कुर्वन्तः सन्ति। संस्कृत पाठशाला क्षेत्रे तेषां महत् प्रदानं वर्तते। तेभ्यः पुरस्कारं प्रदाय संस्कृत साहित्य अकादमी गुजरात सर्वकारः धन्यताम् अनुभवति। अनन्तरं श्री हरकांत माधवजी मेहता शुक्ल यजुर्वेद यजुर्वेदे तेषां गतिः वर्तते। एतेषां वेदज्ञानां सम्मानं कृत्वा संस्कृत साहित्य अकादमी गुजरात सर्वकारः धन्यताम् अनुभवति। एते गिरगढ़ा ग्रामे एतेषां जन्म अभवत्। शिक्षक रूपेण एतैः बहुविधा सेवा प्रदत्ता वर्तते। वेदशास्त्र ज्योतिष कर्मकांड आदि क्षेत्रे ते पारंगताः शिक्षिताः सन्ति। वयम् एतेषां तालिकानादेन अस्माकं हस्ते ध्वजः अपि वर्तते। ध्वजोत्तोलनेन स्वागतं सन्माननं कुर्मः। अनन्तरं शास्त्री घनश्याम भाई त्रिवेदी महोदय शास्त्र पंडित रूपेण तेषां सन्माननं क्रियते। एते महानुभावाः भावनगर निवासिनः सन्ति। यजुर्वेदस्य एतेषाम् अभ्यासः वर्तते। बहुविध महायज्ञेषु आचार्यपदत्वेन सेवा प्रदत्ता वर्तते। आयुर्वेदे अपि एतेषां विशिष्टा गतिः वर्तते। पाठशालायां निःशुल्क वेद विद्यां प्रदाय एते स्वकीयं जीवनं धन्यं कुर्वन्तः सन्ति। वयं धन्यताम् अनुभवामः एतेषां स्वागतं कृत्वा। अधुना युव गौरव पुरस्कारेण डॉक्टर कृणाल जोशी महोदयः सन्मान्यते। एषः महोदयः प्रज्ञाचक्षु वर्तते तथापि संस्कृते श्रीमद्भागवत पुराणे च एतेषां पारंगतत्वम् अस्ति, पांडित्यम् अस्ति। वयं सर्वे तालिकानादेन ध्वजोत्तोलनेन च सन्माननं स्वागतं च कुर्मः। डॉक्टर कृणाल जोशी श्री भागवत विद्यापीठ शोलायाः एषः गौरवभूतः विद्यार्थी वर्तते। गतवर्षस्य युव गौरव पुरस्कारेण एषः सभाज्यते। अकादमी धन्यताम् अनुभवति एतेषां सन्मानं कृत्वा। संस्कृत सेवा सन्मानम् अस्य वर्षस्य प्रदीयते माधवीबेन धर्मेश कुमार ठाकर महोदयायै। यथा अध्यक्षवर्यैः तेषां परिचयः प्रदत्तः
बालकादारभ्य वृद्धपर्यन्तं संस्कृत प्रशिक्षणे एषा महोदया कार्यरता वर्तते, गृहिणी पदे स्थिता वर्तते, तथापि यथा समयं सा संस्कृत सेवां कुर्वती वर्तते। अनन्तरम् अस्य वर्षस्य साहित्य गौरव पुरस्कार प्रदीयते डॉक्टर गिरीश चंद्र ईश्वरलाल ठाकर महोदयाय। स्मृति चिह्नेन सन्मानपत्रेण उत्तरीय वस्त्र प्रदानेन धनादेश पत्रेण च एतेषां स्वागतं क्रियते माननीयैः महामहिम राज्यपाल महोदयैः। एते पालनपुर निवासिनः सन्ति। गुरु इति उपाधिना इति नाम्ना उपनाम्ना ते प्रसिद्धाः सन्ति। बहुषु स्थलेषु बहुषु संस्थासु एतैः सेवा प्रदत्ता वर्तते। गुजराती विश्वकोश सोमनाथ कला विमर्श सदृशेषु प्रकाशनेषु लेखन कार्यं कृतं वर्तते। एतेषां स्वागतं कृत्वा आनन्दम् अनुभवति अकादमी। अधुना डॉक्टर कृष्ण प्रसाद नारायण प्रसाद निरोला महोदयस्य सन्मानं विधीयते। एते महोदयाः वैयाकरणाः, गीता विषये एतेषां विद्यावारिधि पदवी वर्तते। भागवत विद्यापीठे तथा च ब्रह्मर्षि संस्कारधाम्नि एते प्राचार्य पदम् अलङ्कृतवन्तः। संस्कृत भारत्याः गुजरातस्य प्रान्त अध्यक्षरूपेण एते सेवारताः अपि सन्ति। सन्मानम् एतेषां क्रियते। अनन्तरं वाचस्पति पारसनाथ मिश्र महोदयस्य सन्मानं क्रियते। जेतलपुर स्वामीनारायण संस्कृत महाविद्यालयस्य एते प्राचार्याः सन्ति। संस्कृत व्याकरणे एतेषां पाण्डित्यं वर्तते। संपूर्णान् संस्कृत विश्वविद्यालयात् एतेषाम् अभ्यासः वर्तते। अन्यत् बहुभ्यः वर्षेभ्यः गुजराते एतेषां सेवा वर्तते। संस्कृत भारत्याः विद्वत् परिषदः अपि एते अध्यक्षाः सन्ति। अधुना नर्मदा शंकर गिरिजा शंकर राजगौर महोदयस्य सन्मानं क्रियते। एते महानुभावाः शास्त्र पंडित रूपेण सभाजिता भवन्ति। सोला भागवत विद्यापीठे एते प्राध्यापक रूपेण आसन्। बहुषु क्षेत्रेषु एते संस्कृत सेवां कुर्वन्तः सन्ति। एतेषां परिवारः अपि संस्कृत परिवारः वर्तते। एतदपि एतेषां वैशिष्ट्यं वर्तते। गुजरात सर्वकारः संस्कृत साहित्य अकादमी पुरस्कारं प्रदाय धन्यताम् अनुभवति। अधुना युव गौरव पुरस्काराय श्री अमित धीरजलाल गौर महोदयः प्रार्थ्यते। सः आगच्छतु। राज्यपाल महोदयानां हस्तेन ते स्वीकुर्वन्तु सन्मानं। कच्छ निवासिनः एते सन्ति। प्राथमिक शिक्षकाः सन्ति। एते स्वेच्छया केवलं प्राथमिक शिक्षक रूपेण कार्यं कृत्वा संस्कृत सेवायाः व्रतं गृहीतं वर्तते। कच्छ जनपदे बहुविधं संस्कृत कार्यं भवति। तदर्थम् एतेषां महत्वपूर्णं योगदानं वर्तते। एतेषां गृहमपि संस्कृत गृहं वर्तते इति महता आनन्दस्य विषयः वर्तते। अधुना संस्कृत कुटुंब सन्मानेन वयं विभूषितां कुर्मः। श्री जितेंद्र भाई अनंत भाई ब्रह्मभट्ट महोदयं प्रार्थये। अपि च तस्य परिवार जनान् प्रार्थये। यतोहि एते 5 जनाः सन्ति। एते 5 जनाः अपि संस्कृतेन संभाषणं कुर्वन्ति। श्री जितेंद्र कुमार अनंत भाई ब्रह्मभट्ट महोदयः, पुनः सोनलबेन जितेंद्र कुमार ब्रह्मभट्ट महोदया, पुनः ज्येष्ठपुत्रः पार्थ ब्रह्मभट्टः, ऋत्विक ब्रह्मभट्टः अनुजः तस्य, अपि च तस्य पुत्री वर्तते कल्याणी, सापि संस्कृतं संभाषते। एते सर्वेपि संस्कृतेन संभाषणं कुर्वन्ति। गुजरात सर्वकारः संस्कृत साहित्य अकादमी च एतेषां संस्कृत कुटुंब सन्मानेन स्वागतं कृत्वा धन्यताम् अनुभवति। वयमपि तालिकानादेन प्रेरणां गृहीत्वा अस्माकं कुटुंबम्
अपि संस्कृत कुटुंबं स्यात् तदर्थं प्रयतामहे। समस्तः परिवारः अत्र उपस्थितः वर्तते। अस्मिन् क्षणे वयम् एतेषां समेषाम् अपि सन्मानं कुर्मः। एतेषां संस्कारैः पितृचरणयोः संस्कारैः एते अत्र एतादृशं कार्यं कुर्वन्तः सन्ति। वयं धन्यताम् अनुभवामः। प्रतिवर्षम् अनेन पुरस्कारेण सह वयं गौरवपरीक्षा पुरस्कारमपि गौरवपरीक्षायाः अपि पुरस्कारं प्रयच्छामः। संस्कृत गौरव परीक्षा प्रमाणपत्र वितरणं भवति प्रतिवर्षं। यस्याः संस्थायाः सर्वाधिक छात्राः भवन्ति तेभ्यः छात्रेभ्यः प्रोत्साहन रूपेण अत्र पुरस्कारः प्रदीयते। सर्वप्रथमः पुरस्कारः गच्छति सार्थक विद्यामन्दिर मोरबी। तस्य प्रतिनिधिरूपेण श्री किशोर भाई शुक्ल महोदय वर्तते। सः आगत्य इमं पुरस्कारं गृह्णातु। संस्कृत गौरव परीक्षा संपूर्णे भारते केनचित् माध्यमेन संस्कृत प्रचाराय छात्रान् योजयति। मोरबी जनपदे सार्थक विद्यामन्दिर स्थले एतेषां प्रयत्नेन बहवः छात्राः, अनन्तरं मजी मेहता सरस्वती विद्यामन्दिर मोरबी तथैव जागृतिबेन शुक्ल महोदया उपस्थिता वर्तते। सा प्रार्थ्यते राज्यपाल महोदयानां हस्तेन पुरस्कारं शीघ्रं स्वीकरोतु। अपि च अनन्तरं सज्जीभवतु के प्र चौहान कन्या विद्यालय जूनागढ़तः उपस्थिता कोमलबेन भट्ट महोदया। सापि अत्र शीघ्रम् आगच्छतु। संस्कृत गौरव परीक्षायाः द्वितीयः पुरस्कारः प्रदीयते जागृतिबेन शुक्ल महोदयायै। सरस्वती विद्यामन्दिर मोरबी स्थले एषा कार्यं कुर्वती वर्तते। अधुना कोमल बेन भट्ट महोदया आगच्छति। जूनागढ़ जनपदे संस्कृत गौरव परीक्षायाः एषा संयोजिका वर्तते। अस्य विद्यालयस्य छात्राः अधिकाधिकं संस्कृतस्य सेवां कुर्वन्तः सन्ति। अतः अकादमी एतेषां स्वागतं कृत्वा सन्मानं कृत्वा धन्यताम् अनुभवति। मान्याः मंचस्थ महानुभावाः स्थानग्रहणाय प्रार्थ्यन्ते। अधुना अस्य कार्यक्रमस्य मुख्य वक्तव्याय अहं प्रार्थये संस्कृत भारत्याः प्रांत संगठन मंत्री महोदयं श्री हिमांजय पालीवाल महोदयं सः आगच्छतु। अन्यत् मुख्य वक्तव्यं प्रयच्छतु। आदरणीयाः अस्माकं गुजरातस्य राज्यपाल महोदयाः, अस्माकं शिक्षणमन्त्री, संस्कृतिमन्त्री, अस्माकं एतस्य विश्वविद्यालयस्य कुलपति महोदयाः, अस्माकं साहित्य अकादम्याः अध्यक्षः महापात्रः एवं ये आगताः संस्कृतमातुः पुत्राः, सर्वेभ्यो नमो नमः। अद्य संस्कृतोत्सवः कार्यक्रमः केवलं सम्मानकार्यक्रमः न, संस्कृतोत्सवकार्यक्रमः अस्ति। यस्मिन् भारते संस्कृतं बालानां प्रेङ्खागीतानि अपि भवन्ति स्म, यस्मिन् भारते भारतस्य भाषा, सम्पर्कभाषा, लोकभाषा संस्कृतं भवति स्म, तस्मिन् भारते वयं संस्कृतोत्सव कार्यक्रमं कुर्वन्तः स्मः। वस्तुतः आनन्दस्य विषयः अपि परं दुःखस्य विषयः अपि। इदानीं भारते संस्कृतस्य अध्ययनं भवति, परं तथापि जनाः वदन्ति संस्कृत इज ए डेड लैंग्वेज। किमर्थं वदन्ति? कारणं संस्कृतं केवलं ग्रन्थभाषा अस्ति, संस्कृतं मुखे नास्ति। वयम् अत्र गीतम् उक्तवन्तः, कालिदासः जने जने कंठे कंठे संस्कृतम् इति उक्तं। केवलं पुस्तके संस्कृतम् इति उक्तं नास्ति, गेहे गेहे संस्कृतम् इति उक्तं। परं किम् अस्माकं भारते तो त्यजतु, कालिदासः उक्त जने जने कंठे कंठे संस्कृतम् इति अस्ति, परं किं संस्कृत क्षेत्रे अपि संस्कृतम् अस्ति वा? किं संस्कृत क्षेत्रे अपि कंठे संस्कृतम् अस्ति वा? नास्ति।
संस्कृतकक्षा अस्ति परं संस्कृतं नास्ति, संस्कृतविद्यालयः अस्ति परं संस्कृतं नास्ति, संस्कृतपाठशाला अस्ति परं संस्कृतं नास्ति, संस्कृतमहाविद्यालयः अस्ति परं संस्कृतं नास्ति, संस्कृतविश्वविद्यालयः अस्ति परं संस्कृतं नास्ति। केवलं पुस्तके अस्ति, रटनम् अस्ति। किमर्थं? किमर्थं संस्कृतस्य पाठनं भाषारूपेण न पाठ्यते? वस्तुतः संस्कृतम् इत्युक्ते भाषा, भाष्यते इति भाषा, भाषणमेव नास्ति तर्हि संस्कृतं कथं? ब्रिटिश समये, ब्रिटिशतः पूर्वं भारते सर्वत्र संस्कृतम् आसीत्, संस्कृत माध्यमेन पाठनं भवति स्म। विज्ञानं स्वीकरोतु, गणितं स्वीकरोतु, भौतिकं स्वीकरोतु, रसायनं स्वीकरोतु, ये केऽपि विषयाः आसन् तेषां सर्वेषां विषयाणां पाठनं संस्कृत माध्यमेन भवति स्म। प्रमाणं पश्यामः। किं प्रमाणं? भारतस्य पाण्डुलिपि ग्रन्थाः सन्ति, मेन्युस्क्रिप्ट्स् ग्रन्थाः, 45 लाख मेन्युस्क्रिप्ट ग्रन्थाः भारते सन्ति। 1800 सेञ्चुरी पर्यन्तं पश्यामः चेत् तेषाम् अनुवादः अपि संस्कृतमाध्यमेन अस्ति। संस्कृतस्य अनुवादः संस्कृतमाध्यमेन अस्ति, न तु भारतस्य इतरभाषासु। 1800 सेञ्चुरी अनन्तरं ब्रिटिश् आगमनानन्तरं भारते अनुवाद पद्धति आनीता, अनुवाद पद्धति आनीता। एतस्य अर्थः संस्कृतस्य विश्वे यत्र कुत्रापि पश्यतु, हिंदी माध्यमेन पाठ्यते, इंग्लिश माध्यमेन पाठ्यते, कन्नड़ माध्यमेन पाठ्यते, मलयालम माध्यमेन पाठ्यते, फ्रेंच माध्यमेन पाठ्यते, जर्मनी माध्यमेन पाठ्यते, पर संस्कृतं विश्वे सर्वत्र अन्य भाषा माध्यमेन पाठ्यते। किमर्थं? कारणं संस्कृतस्य नाशः भवेत्। तदर्थं ब्रिटिश समये ब्रिटिश जना अनुवाद पद्धतिम् आनीतवन्तः। अनुवाद पद्धति आगता इति कारणेन संस्कृत छात्राणां निर्माणं जातं, संस्कृत उपाधिधाराणां निर्माणं जातं, परं कंठे कंठे संस्कृतं नास्ति। कारणं भाषा शिक्षणमेव नास्ति। इदानीं BA MA PhD करोति, भवतः नाम किम् इति पृच्छामः चेत् आकाशं पश्यति। किमर्थम् आकाशं पश्यति? नहीं, मैंने PhD किया है इति गर्वेण वदति, पर प्रश्नं कुर्मः चेत् उत्तरं नास्ति। हम पृष्टवान्, भाई आप क्यों नहीं संस्कृत बोल सकते? महोदय, पाठ्यक्रमे एव नास्ति, पाठ्यक्रमे विषय पाठनम् अस्ति, भाषा पाठनं नास्ति। भाषा पाठनं न भवति इति कारणेन यस्मिन् भारते संस्कृत जनभाषा आसीत्, इदानीं भारते मुखे संस्कृतं नास्ति। यदि वयमपि पुनः तादृश ब्रिटिश समय या पद्धति अस्ति, इदानीं तो वयं स्वतन्त्रम् आरब्धम् अस्ति। भारतस्य तन्त्रं भारतीय पद्धति अस्ति, भाषा पाठनं भवेत्, भाषा संस्कृत माध्यमेन भवेत् इति भारतस्य पद्धति अस्ति, भारतीय परंपरा अस्ति। सा भारतीय पद्धति पुनः अस्माभिः भारते आनीतव्या। पुनः यस्मिन् भारते सर्वत्र आपणे, विपण्यां, कार्यालये, रेलयाने, लोकयाने सर्वत्र संस्कृत सम्भाषणं श्रूयते स्म। केवलं तत् न, प्रशासनिककार्याणि संस्कृतमाध्यमेन भवति स्म। प्रशासनं स्वीकरोतु वा, राज्यसर्वकारः स्वीकरोतु वा, मन्त्रिणः भवतु, अस्माभिः अस्माकं प्रयत्नेन भारतस्य भागद्वयं कुर्मः। एकं यः संस्कृतं जानाति, द्वितीयं संस्कृतं न जानाति। इदानीं ये संस्कृतं न जानन्ति तेषां सर्वेषां कंठे कंठे संस्कृतं भवेत्। तदर्थम् अस्माभिः प्रयत्नः करणीयः। तदा एव कालिदासस्य स्वप्नं पूर्णं भविष्यति। भाषायाः वयं सर्वे विद्वांसः सन्ति। भाषायाः 4 कौशलानि भवन्ति: श्रवणं, भाषणं, पठनं, लेखनं। कक्षायां श्रवणं नास्ति, भाषणं नास्ति, केवलं पठनं लेखनं भवति और पाठ्यते भाषा। अरे भाई, भाषा भवनं नास्ति, विषय भवनं। हम महोदय, कुलपति महोदय बहुवारम् उक्तवान्, अस्माकं गुजरात विश्वविद्यालयस्य भवन्तः भाषा भवनस्य स्थाने विषय भवनं स्थापयन्तु। कारणं तत्र भाषा नास्ति। भाषा भवनं भवेत् तर्हि मुखे भाषा भवेत्। तदर्थम् अस्माभिः प्रयत्नः करणीयः। तदर्थं वयं संस्कृतेन सम्भाषणं कुर्मः। संस्कृतद्वारा, सम्भाषणस्य द्वारा पुनः भाषायाः पुनर्जीवनं कुर्मः। भाषायाः पुनर्जीवनं भवति तर्हि अस्माकं ये भारतस्य श्रेष्ठाः विचाराः सन्ति, उत्तमाः विचाराः सन्ति, तेषां विचाराणां पुनः आगमनं भारते भविष्यति। अस्माकं संस्कृतेः रक्षणं भविष्यति। यदि संस्कृतेः रक्षणं भवति तर्हि भारतस्य पुनर्जीवनं भविष्यति। यदि भारतस्य पुनर्जीवनं भवति, भारत विश्वगुरु भवति। भारत विश्वगुरु भवति तदा विश्वस्य कल्याणं भवति। अतः संभाषण द्वारा विश्वस्य कल्याणम्
इति अस्माकं संस्कृतभारत्याः अपि लक्ष्यमस्ति। अस्माकं सर्वेषां संस्कृतविदुषाम् अत्र सर्वे संस्कृत अध्यापकाः प्राध्यापकाः सर्वे उपविष्टाः सन्ति। किञ्चित् व्यक्तिगतस्वार्थं त्यक्त्वा संस्कृतस्य भाषा पुनर्जीवनार्थं यदि वयम् अग्रिमं स्वप्नं पश्यामः, एतत् कार्यम् अस्माकम् अस्ति, संस्कृतजनानाम् अस्ति, न तु सर्वकारस्य। सर्वकारः पृष्ठे आगमिष्यति, परं प्रयत्नाः तु अस्माभिः करणीयाः सन्ति। पुनः भाषा पुनर्जीवनम् अस्माभिः भारते आनीतव्यमस्ति, संस्कृतम् आनीतव्यमस्ति। संस्कृतं गतम् इति कारणेन अस्माकं भारतस्य भारतीयभाषाः नष्टा। इदानीं गुजराते गुजराती भाषा रक्षणार्थं प्रस्तावाः पारिता। गुजराती भाषा रक्षणार्थं खिचड़ी भाषायाः न आदरणीयाः अस्माकं गुजरातस्य राज्यपाल महोदयाः, अस्माकं शिक्षणमन्त्री, संस्कृतिमन्त्री, अस्माकं एतस्य विश्वविद्यालयस्य कुलपति महोदयाः, अस्माकं साहित्य अकादम्याः अध्यक्षः महापात्रः, एवं ये आगताः संस्कृतमातुः पुत्राः, सर्वेभ्यो नमो नमः। अद्य संस्कृतोत्सवः कार्यक्रमः केवलं सम्मानकार्यक्रमः न, संस्कृतोत्सवकार्यक्रमः अस्ति। यस्मिन् भारते संस्कृतं बालानां प्रेङ्खागीतानि अपि भवन्ति स्म, यस्मिन् भारते भारतस्य भाषा सम्पर्कभाषा लोकभाषा संस्कृतं भवति स्म, तस्मिन् भारते वयं संस्कृतोत्सव कार्यक्रमं कुर्वन्तः स्मः। वस्तुतः आनन्दस्य विषयः अपि, परं दुःखस्य विषयः अपि। इदानीं भारते संस्कृतस्य अध्ययनं भवति, परं तथापि जनाः वदन्ति संस्कृत इज ए डेड लैंग्वेज। किमर्थं वदन्ति? कारणं संस्कृतं केवलं ग्रन्थभाषा अस्ति, संस्कृतं मुखे नास्ति। वयम् अत्र गीतम् उक्तवन्तः, कालिदासः जने जने कंठे कंठे संस्कृतम् इति उक्तं। केवलं पुस्तके संस्कृतम् इति उक्तं नास्ति, गेहे गेहे संस्कृतम् इति उक्तं। परं किम् अस्माकं भारते तो त्यजतु, कालिदासः उक्त जने जने कंठे कंठे संस्कृतम् इति अस्ति, परं किं संस्कृतक्षेत्रे अपि संस्कृतम् अस्ति वा? किं संस्कृतक्षेत्रे अपि कंठे संस्कृतम् अस्ति वा? नास्ति। संस्कृतकक्षा अस्ति, परं संस्कृतं नास्ति। संस्कृतविद्यालयः अस्ति, परं संस्कृतं नास्ति। संस्कृतपाठशाला अस्ति, परं संस्कृतं नास्ति। संस्कृतमहाविद्यालयः अस्ति, परं संस्कृतं नास्ति। संस्कृतविश्वविद्यालयः अस्ति, परं संस्कृतं नास्ति। केवलं पुस्तके अस्ति, रटनम् अस्ति। किमर्थं? किमर्थं संस्कृतस्य पाठनं भाषारूपेण न पाठ्यते? वस्तुतः संस्कृतम् इत्युक्ते भाषा, भाष्यते इति भाषा, भाषणमेव नास्ति, तर्हि संस्कृतं कथं? ब्रिटिश समये, ब्रिटिशतः पूर्वं भारते सर्वत्र संस्कृतम् आसीत्। संस्कृत माध्यमेन पाठनं भवति स्म। विज्ञानं स्वीकरोतु, गणितं स्वीकरोतु, भौतिकं स्वीकरोतु, रसायनं स्वीकरोतु, ये केऽपि विषयाः आसन् तेषां सर्वेषां विषयाणां पाठनं संस्कृतमाध्यमेन भवति स्म। प्रमाणं पश्यामः। किं प्रमाणं? भारतस्य पाण्डुलिपि ग्रन्थाः सन्ति, मेन्युस्क्रिप्ट्स् ग्रन्थाः। 45 लाख मेन्युस्क्रिप्ट ग्रन्थाः भारते सन्ति। 1800 सेञ्चुरी पर्यन्तं पश्यामः चेत् तेषाम् अनुवादः अपि संस्कृतमाध्यमेन अस्ति। संस्कृतस्य अनुवादः संस्कृतमाध्यमेन अस्ति, न तु भारतस्य इतरभाषासु। 1800 सेञ्चुरी अनन्तरं ब्रिटिश आगमनानन्तरं भारते अनुवाद पद्धति आनीता। अनुवाद पद्धति आनीता। एतस्य अर्थः संस्कृतस्य विश्वे यत्र कुत्रापि पश्यतु, हिंदी माध्यमेन पाठ्यते, इंग्लिश माध्यमेन पाठ्यते, कन्नड़ माध्यमेन पाठ्यते, मलयालम माध्यमेन पाठ्यते, फ्रेंच माध्यमेन पाठ्यते, जर्मनी माध्यमेन पाठ्यते, पर संस्कृतं विश्वे सर्वत्र अन्य भाषा माध्यमेन पाठ्यते। किमर्थं? कारणं संस्कृतस्य नाशः भवेत्। तदर्थं ब्रिटिश समये ब्रिटिश जना अनुवाद पद्धतिम् आनीतवन्तः। अनुवाद पद्धति आगता इति कारणेन संस्कृत छात्राणां निर्माणं जातं, संस्कृत उपाधिधाराणां निर्माणं जातं, परं कंठे कंठे संस्कृतं नास्ति। कारणं भाषा शिक्षणमेव नास्ति।
इदानीं BA MA PhD करोति, भवतः नाम किम् इति पृच्छामः चेत् आकाशं पश्यति। किमर्थम् आकाशं पश्यति? नहीं, मैंने PhD किया है इति गर्वेण वदति, पर प्रश्नं कुर्मः चेत् उत्तरं नास्ति। हम पृष्टवान्, भाई आप क्यों नहीं संस्कृत बोल सकते? महोदय, पाठ्यक्रमे एव नास्ति। पाठ्यक्रमे विषय पाठनम् अस्ति, भाषा पाठनं नास्ति। भाषा पाठनं न भवति इति कारणेन यस्मिन् भारते संस्कृत जनभाषा आसीत्, इदानीं भारते मुखे संस्कृतं नास्ति। यदि वयमपि पुनः तादृश ब्रिटिश समय या पद्धति अस्ति, इदानीं तो वयं स्वतन्त्रम् आरब्धम् अस्ति। भारतस्य तन्त्रं भारतीय पद्धति अस्ति, भाषा पाठनं भवेत्, भाषा संस्कृत माध्यमेन भवेत् इति भारतस्य पद्धति अस्ति, भारतीय परंपरा अस्ति। सा भारतीय पद्धति पुनः अस्माभिः भारते आनीतव्या। पुनः यस्मिन् भारते सर्वत्र आपणे, विपण्यां, कार्यालये, रेल्याने, लोकयाने सर्वत्र संस्कृत सम्भाषणं श्रूयते स्म। केवलं तत् न, प्रशासनिक कार्याणि संस्कृत माध्यमेन भवति स्म। प्रशासनं स्वीकरोतु वा राज्य सर्वकारः स्वीकरोतु वा मन्त्रिणः भवतु, अस्माभिः अस्माकं प्रयत्नेन भारतस्य भागद्वयं कुर्मः। एकं यः संस्कृतं जानाति, द्वितीयं संस्कृतं न जानाति। इदानीं ये संस्कृतं न जानन्ति तेषां सर्वेषां कण्ठे कण्ठे संस्कृतं भवेत्, तदर्थम् अस्माभिः प्रयत्नः करणीयः। तदा एव कालिदासस्य स्वप्नं पूर्णं भविष्यति। भाषायाः वयं सर्वे विद्वांसः सन्ति। भाषायाः 4 कौशलानि भवन्ति: श्रवणं, भाषणं, पठनं, लेखनं। कक्षायां श्रवणं नास्ति, भाषणं नास्ति, केवलं पठनं लेखनं भवति और पाठ्यते भाषा। अरे भाई, भाषा भवनं नास्ति, विषय भवनम्। अहं महोदय कुलपति महोदय बहुवारम् उक्तवान्, अस्माकं गुजरात विश्वविद्यालयस्य भवन्तः भाषा भवनस्य स्थाने विषय भवनं स्थापयन्तु। कारणं तत्र भाषा नास्ति। भाषा भवनं भवेत् तर्हि मुखे भाषा भवेत्, तदर्थम् अस्माभिः प्रयत्नः करणीयः। तदर्थं वयं संस्कृतेन सम्भाषणं कुर्मः। संस्कृतद्वारा, सम्भाषणस्य द्वारा पुनः भाषायाः पुनर्जीवनं कुर्मः। भाषायाः पुनर्जीवनं भवति तर्हि अस्माकं ये भारतस्य श्रेष्ठाः विचाराः सन्ति, उत्तमाः विचाराः सन्ति, तेषां विचाराणां पुनः आगमनं भारते भविष्यति। अस्माकं संस्कृतेः रक्षणं भविष्यति। यदि संस्कृतेः रक्षणं भवति तर्हि भारतस्य पुनर्जीवनं भविष्यति। यदि भारतस्य पुनर्जीवनं भवति, भारत विश्वगुरु भवति। भारत विश्वगुरु भवति तदा विश्वस्य कल्याणं भवति। अतः संभाषण द्वारा विश्वस्य कल्याणम् इति अस्माकं संस्कृत भारत्याः अपि लक्ष्यम् अस्ति। अस्माकं सर्वेषां संस्कृत विदुषाम्, अत्र सर्वे संस्कृत अध्यापकाः, प्राध्यापकाः सर्वे उपविष्टाः सन्ति। किञ्चित् व्यक्तिगत स्वार्थं त्यक्त्वा संस्कृतस्य भाषा पुनर्जीवनार्थं यदि वयम् अग्रिमं स्वप्नं पश्यामः, एतत् कार्यम् अस्माकम् अस्ति, संस्कृत जनानाम् अस्ति, न तु सर्वकारस्य। सर्वकारः पृष्ठे आगमिष्यति, परं प्रयत्नः तु अस्माभिः करणीयाः सन्ति। पुनः भाषा पुनर्जीवनम् अस्माभिः भारते आनीतव्यम् अस्ति, संस्कृतम् आनीतव्यम् अस्ति। संस्कृतं गतम् इति कारणेन अस्माकं भारतस्य भारतीय भाषाः नष्टा। इदानीं गुजराते गुजराती भाषा रक्षणार्थं प्रस्तावाः पारिता। गुजराती भाषा रक्षणार्थं, खिचड़ी भाषायाः न। जनाः खिचड़ीम् इच्छन्ति इति कारणेन ते गुजरातीं न वदन्ति, खिचड़ीं वदन्ति। पर अस्माभिः खिचड़ी भाषायाः रक्षणं न करणीयं, गुजराती भाषायाः रक्षणं करणीयम् अस्ति। इदानीं यथा वयं वदामः गुजराती, शुं मजामा छो? मजा, मजा शब्द गुजराती नास्ति। किमर्थं गुजराती? तर्हि अरे एतत् तो फारसी शब्दः अस्ति। तर्हि किं मजे से पहले गुजरात में लोग मजे में नहीं थे क्या? नहीं, पहले गुजराती लोग आनंद में थे। शुं आनंद में छो? संस्कृतं गतम् इति कारणेन गुजरातस्य आनन्दं गतं, मजा आगतं। मजा आनंद मध्ये अंतरम् अस्ति। आनन्दस्य भावः भिन्नः अस्ति, मजा शब्दस्य भिन्नः अस्ति। अतः गुजराती भाषा मजा, तत् काले रजा छे, रजा गुजराती अस्ति वा? भवन्तः गुजराती अध्यापकः नास्ति तर्हि किं? रजातः पूर्वं गुजराती शब्दः कः आसीत्? काले अवकाश छे, अवकाश शब्दः। तर्हि एतादृशान् तद् अर्जी, मर्जी, फर्जियात्, मर्जियात् गुजराती न सन्ति। तर्हि गुजराती भाषा रक्षणं कथं भविष्यति? एतेषान् विकल्पान् यदि चिन्तयति, शुद्ध गुजराती एट्ले संस्कृतम्। इदानीं कचेरी,
कचेरी शब्दस्य विकल्पः कः? गुजराती विकल्प कः कचेरी शब्दस्य? कार्यालय. मारे कार्यालय जवानुं छे, गुजराती स्तरः वर्धित, गुजराती रक्षिता. कचेरी जवानुं छे तर्हि गुजराती रक्षिता नास्ति. तदर्थं संस्कृतम् आवश्यकं. संस्कृतं नास्ति, गुजराती भाषा नास्ति. तदर्थम् अस्माभिः गुजराती भाषा रक्षणार्थं संस्कृतं पठनीयं. केवलं संस्कृत जनाः संस्कृतं पठेयुः इति न, सर्वे जनाः संस्कृतं पठेयुः. स्व गुजराती भाषा, मराठी भाषा, कन्नड़ भाषा, मलयालम भाषा, हिंदी भाषा सर्वेषां रक्षणं संस्कृत द्वारा एव भवितुमर्हति, सम्भाषण द्वारा एव भवितुमर्हति. तदर्थम् एतस्मिन् संस्कृत उत्सव कार्यक्रमे एतत् महत्वपूर्णं निवेदनमस्ति. सर्वेषां कृते भवन्तः संस्कृतं प्रति आगच्छन्तु, सम्भाषणं कुर्वन्तु, भाषा पुनर्जीवनं कुर्वन्तु, स्वस्य गुजराती भाषा रक्षणं कुर्वन्तु. गुजराती भाषा रक्षणं भवति चेत् गुजराती संस्कृति रक्षिता भविष्यति. नो चेत संस्कृति भी गच्छति. इदानीं कोऽपि मिलितवान् वदति मारा पिताजी ओफ થઈ ગયા. अरे भाई ओफ થઈ ગયા इत्युक्ते किं? पहले ओन थे क्या? ओफ થઈ ગયા. अरे यः दिवंगतः, तस्य कृते अपि वयं संस्कार रूपेण एकं वाक्यं वक्तुं न शक्नुमः. दिवंगतः वक्तुं शक्यते. दिवंगत થઈ ગયા न ओफ થઈ ગયા. अरे ओके बटन है जो पिंजाब ओन आप थे जॉब ओफ થઈ ગયા. गुजराती भाषायाः रक्षणं करणीयं. खिचडीं खादन्तु परं गुजराती भाषा रक्षणं करणीयम् इति एतस्मिन् शुभ प्रसंगे अहं निवेदनं करोमि, प्रार्थनां करोमि. एतादृश एक उत्तमः प्रसंगः. अत्र संस्कृत जगत जनाः, संस्कृत के लोग बैठे हैं. एतेषां मनसि एकं निवेदनं चलति. निवेदन जो चल रहा है तेषां पक्षतः प्रतिनिधि रूपेण अहं वदामि. भारते सर्वत्र संस्कृत माध्यमेन पाठनं भवति. संस्कृत माध्यमेन बीएड व्यवस्था अस्ति. परं गुजराते संस्कृत माध्यमेन बीएड पठितुं व्यवस्था नास्ति. एकापि बीएड पठितुं महाविद्यालयः नास्ति. अतः सर्वेषां प्रतिनिधिरूपेण मम निवेदनमस्ति. अत्र राज्यसर्वकारस्य प्रतिनिधयः अत्र सन्ति. अस्माकं गुजराते अन्य राज्यं गच्छामः, क्या आपके गुजरात में बीएड नहीं है संस्कृत में इति पृच्छन्ति. मम बहु दुःखं भवति. अतः एतत् दुःखं मम प्रकटितवान्. अहम् अतः प्रार्थनां करोमि यावत् शीघ्रम् अत्र संस्कृत माध्यमेन बीएड आरम्भः भवेत्. तदर्थम् एकं निवेदनमस्ति. भवन्तः स्वागतं कुर्वन्तु. अस्तु. संस्कृत भारतं, समर्थ भारतं, वदतु संस्कृतं, जयतु भारतं. धन्यवादाः. धन्यवादः. समयस्य अस्माकं बाधा भवति. एतेषाम् ओजस्वी वक्तव्यं श्रोतुम् अस्माकम् अधुनापि मनः वर्तते, परन्तु समयस्य अवधानम् अस्माभिः ध्यातव्यं भवति. मान्याः कुलपतयः अपि स्वकीयं वक्तव्यं निष्कासितवन्तः. अधुना अहम् अतिथिविशेष महोदयस्य उद्बोधनाय प्रार्थये. माननीय मंत्री श्री ईश्वर सिंह पटेल महोदयं. सः महोदयः क्रीडा युव सांस्कृतिक प्रवृत्ति विभागस्य माननीय मंत्री महोदय वर्तते. सः स्वकीयम् उद्बोधनं दास्यति. संस्कृत साहित्य अकादमी गांधीनगर द्वारा आयोजित संस्कृत उत्सव प्रसंगे उपस्थित महामहिम राज्यपाल श्री आदरणीय श्री ओम प्रकाश कोहली जी, गुजरात सरकारना वरिष्ठ मंत्री अमरा मार्गदर्शक आदरणीय श्री भूपेन्द्र सिंह जी, गुजरात साहित्य अकादमीना अध्यक्ष महोदय पद्मश्री डॉक्टर विष्णुभाई पंड्या जी, गुजरात यूनिवर्सिटीना कुलपति माननीय श्री हिमांशु पंड्या, संस्कृत भारती अमदावादना प्रांत संगठन मंत्री माननीय श्री हिमांजय पालीवाल जी, गुजरात साहित्य अकादमीना महामात्र डॉक्टर अजय सिंह जी तथा विविध क्षेत्रों में उत्कृष्ट प्रदान करनार पुरस्कार विजेताश्रीओ तथा मोटी संख्या में उपस्थित संस्कृत प्रिय नागरिकों, मित्रों, अपना सौनी प्राचीनतम भाषा एटले संस्कृत. आदि अनादि समय थी संस्कृत अने संपूर्णपणे वैज्ञानिक दृष्टिकोणथी रचायेली भाषा एवी संस्कृत भाषाए आपणे भव्य अने भातीगर ऐतिहासिक वारसानी धरोहर आपी छे. मित्रों, प्राचीन समय थी लोकभाग्य भाषा एवी संस्कृत भाषाना संवर्धन माटे कार्यरत विद्वानों समये समये सन्मान करातुं रह्युं छे. संस्कृत पंडितोनुं राजदरबारमां पण अनोखुं स्थान हतुं, जेमणे पोतानुं समग्र जीवन विद्याभ्यास अने शास्त्रों ग्रंथोनी रचनामां संबंधित करी दीधुं एवा गुरु वशिष्ठजी,
વિશ્વામિત્રજી, દ્રોણાચાર્યજી, વેદ વ્યાસજીને આપણે આજે પણ આદર અને સન્માનથી યાદ કરીએ છીએ. સમયાંતરે સંસ્કૃત ભાષાનું ચલણ અને ઉપયોગિતા ઘટતી ગઈ, સાથે જ સંસ્કૃત ક્ષેત્રે કાર્યરત વિદ્વાનોની સંખ્યા પણ ઘટતી ગઈ. પરંતુ આજે પણ આપણી પ્રાચીનતમ અને સંપૂર્ણ શાસ્ત્રાર્થવાળી ભાષાના સંવર્ધન અને જતન માટે કાર્ય કરનાર વિલ્લાઓના સન્માનની જવાબદારી ગુજરાત સરકારના યુવા સેવા અને સાંસ્કૃતિક પ્રવૃત્તિઓના વિભાગ હેઠળ કાર્યરત સંસ્કૃત સાહિત્ય અકાદમી દ્વારા આ પરંપરાને પુનઃ પ્રસ્થાપિત કરી પ્રતિ વર્ષ વેદશાસ્ત્ર પારંગત સંસ્કૃત ભાષાના પંડિતોનું સન્માન કરવામાં આવે છે. સંસ્કૃત સાહિત્ય ક્ષેત્રે સર્જન, સંશોધન અને સંપાદન ક્ષેત્રે કાર્ય કરનાર વિદ્વાનોને પણ સાહિત્ય ગૌરવ પુરસ્કાર તથા યુવાનોને યુવા ગૌરવ પુરસ્કાર તથા એક જ પરિવારના સૌથી વધુ સભ્યો સંસ્કૃત ભાષાનો ઉપયોગ કરતા હોય, બોલતા હોય અને પરિવારનું પણ વિશેષ સન્માન કરવામાં આવે છે. મિત્રો, આ ગુજરાત રાજ્ય સંસ્કૃત સાહિત્ય અકાદમી દ્વારા સંસ્કૃત ભાષાના પ્રચાર પ્રસાર માટે પણ વિવિધ યોજનાઓ અમલમાં છે, જેમાં સંસ્કૃત ભાષાના પુસ્તકોના પ્રકાશન માટે આર્થિક સહાય, શ્રેષ્ઠ પુસ્તકોને પારિતોષિક, વૃદ્ધ અને સહાયપત્ર વિદ્વાનોને માસિક આર્થિક સહાય, અનુવાદિત પુસ્તકો માટે સહાયની યોજનાઓ કાર્યરત છે. મિત્રો, સંસ્કૃત ભાષા એટલી સચોટ અને વૈજ્ઞાનિક છે કે જ્યારે કોમ્પ્યુટર માટે કોઈ ભાષાની પસંદગીની વાત આવી તો સમગ્ર વિશ્વની બધી ભાષાઓમાંથી સંસ્કૃત ભાષાની પસંદગી કરવામાં આવી. મિત્રો, પ્રાદેશિક ભાષાઓની ઉપયોગિતા જે તે પ્રદેશ કે રાજ્ય પૂરતી સીમિત હોય છે, જ્યારે સંસ્કૃત ભાષા સમગ્ર દેશની ભાષા છે. દેશની એકતા, અખંડિતતા અને સાંસ્કૃતિક વારસાની જાળવણીનું સુંદર કાર્ય સંસ્કૃત ભાષા દ્વારા થઈ રહ્યું છે. પરંતુ સાથે સાથે એ વાસ્તવિકતા પર સ્વીકાર કરવો પડે કે આજે સંસ્કૃત ભાષાનો ઉપયોગ એ કરનારાઓની સંખ્યા ખૂબ જ ઝડપથી ઘટી રહી છે. આપણા સૌના જીવનમાં વેદ, ઉપનિષદ, પુરાણો, ગ્રંથો થકી માનવને વિશ્વકક્ષાના માનવ બનાવવાનું પ્રેરક બળ પ્રાપ્ત થાય છે. એવી સંસ્કૃત ભાષાની સેવા કરનારા સૌ પુરસ્કાર વિજેતાઓને આદરપૂર્વક નમન કરી એઓનું કાર્ય વધુ વિકાસ પામે એવી શુભકામનાઓ વ્યક્ત કરું છું. આયોજકો સંસ્થાઓને સંસ્કૃતિના ઉત્થાન, સંસ્કારિતાની સુવાસ પ્રસરાવવાનું કાર્ય ઉત્તમ રીતે આયોજિત કરવા બદલ તમામને હું ખૂબ અભિનંદન પાઠવું છું. વંદે માતરમ. ભારત માતા કી જય. धन्यवादः महोदयानाम्. अधुना अहम् अस्य गुजरातविश्वविद्यालयस्य कुलपति महोदयं श्री हिमांशु पंड्या महोदयं अतिथिविशेषरूपेण उद्बोधनाय प्रार्थये. परम श्रद्धेय महामहिम श्री माननीय कैबिनेट मंत्री श्री शिक्षण, माननीय मंत्री श्री युवक कल्याण, મંચસ્થ મહાનુભાવો પદ્મશ્રી વિષ્ણુભાઈ અને હિમાંજયભાઈ બેયનું એકદમ પ્રખર ભાષણ સાંભળ્યા પછી બે એસાઇનમેન્ટ તો મળ્યા છે. એક છે કે કાલિદાસ ઉપર જે નૃત્ય નાટિકા થાય છે એવું ગુજરાતના સંસ્કૃત ઉપર કામ કર્યું અને સાહિત્ય ઉપર કામ કર્યું એવા લોકો ઉપર એક નૃત્ય નાટિકાનું આયોજન કરવું. અને હિમાંજયભાઈએ તો સૂચક ગર્ભિત ધમકી પણ આપી દીધી કે વિશ્વવિદ્યાલયનું કામ શું હોય છે. આપ સૌ વિદ્વાન બેઠા છો અહીંયા આગળ, યુનિવર્સિટીના વ્યવસ્થાપક તરીકે એક એવું હોય કે તમે જે પ્રપોઝલ લાવો એને અમે સ્વીકાર કરીએ અને બને તેટલી મદદ કરીએ, ક્યારેક પ્રોત્સાહન પણ આપીએ કે આ નથી કરતા તો આગળ કરો. એના ભાગરૂપ કદાચ પહેલીવાર ગુજરાત યુનિવર્સિટીમાં સંસ્કૃત સંભાષણ કેન્દ્રનો પ્રારંભ થયો. રાઉન્ડ ધ યર આ પ્રક્રિયા ચાલુ રહેવાની છે. અહીંયા આગળ સંસ્કૃત સંભાષણ કેન્દ્ર ચાલુ રહેશે. પોતે સ્વનિર્ભર થઈ જાય ત્યાં સુધી થોડું થોડું વેતન આપવાના ભાગરૂપ પૈસા લઈશું, પણ પછી ઇટ વિલ બી ફ્રી ઓફ ચાર્જ. દેટ આઈ એશ્યોર યુ. રહ્યો સવાલ બીએડના કોર્સનો, તો યુનિવર્સિટીને કોઈની મંજૂરી લેવાની હોતી નથી. હિમાંજયભાઈ, હું આપને વિનંતી કરીશ કે આપની ટીમને કહો કે એક પ્રપોઝલ આપે, ઇમિડિયેટલી એક્સેપ્ટ કરી લઈશું. માનનીય મુખ્યમંત્રી શ્રી આ હોલમાં એક વર્ષ પહેલાં જ્યારે આવ્યા ત્યારે એમણે ગુજરાતી ભાષા નીતિ બનવા માટે ચિંતા વ્યક્ત કરી હતી અને કદાચ રેકોર્ડ બ્રેકિંગ ટાઈમમાં 1.5 મહિનામાં કોઈ નીતિ બની હોય એવું રાજ્ય સરકારમાં પહેલીવાર થયું હશે. અને 1.5 મહિનામાં ગુજરાતી ભાષા નીતિ બનાવી અને આંબેડકર યુનિવર્સિટીના કુલપતિ શ્રી જાની સાહેબ અને અમે લોકોએ આંબેડકર યુનિવર્સિટીમાં એનું લોકાર્પણ કરેલું. એવી જ રીતે સંસ્કૃતને લગતી કોઈ પણ વાત હશે
એના માટે અમે દિવસ રાત નહીં જોઈએ. વી આર રેડી ટુ ડુ એનીથિંગ. દિનેશજી અહીંયા બેઠા છે. લાસ્ટ યર જ્યારે અહીંયા આવ્યા ત્યારે એ વાત કરી કે એ એન્જિનિયર છે, પોતે એમટેક થયેલા છે. ક્યારેય સંસ્કૃત ભણ્યા નહોતા, શીખ્યા નહોતા. સંસ્કૃત ઉપર પ્રેમ થયો અને સંસ્કૃત બોલતા શીખ્યા. આજે સંસ્કૃતમાં જ બોલે છે. વિચાર કરવા જેવું એવું છે કે હ્યુમેનિટીઝ કે ભાષામાંથી નહીં આવવા છતાં ટેકનોલોજીનો માણસ છે, પણ સંસ્કૃતની ઉપર આટલો બધો પ્રેમ જાગ્યો. એમની સાથે જ વાત થઈ હતી ત્યારે એમણે એવી વાત કરેલી કે એક હથિયારથી બધાને હાંકવામાં આવ્યા અને એ થયું ઇંગ્લિશ. જ્યારે ગુજરાતીનું સિંચન થતું હતું ત્યાં સુધી બધું સલામત હતું, પણ મેકોલે જે ન કરી શક્યા એ ફક્ત ઇંગ્લિશ કરીને ગયું. આજે એવું છે કે કોઈ પણ સ્ક્રિપ્ટ, કોઈ પણ લિટરેચર, કોઈ પણ રેફરન્સ તમે કોટ કરો તો એ ઇંગ્લિશમાં હોય છે. એનું મહત્ત્વ વધી જાય છે, એનું પ્રાધાન્ય વધી જાય છે. એટલે જે બોલાય છે એ સંદર્ભની ભાષા એક જ છે, એ છે ઇંગ્લિશ છે. તમિલ, તેલુગુ, કન્નડ, મલયાલી, ગુજરાતી, પંજાબી, બેંગોલી, મરાઠી, આ વિસ્તારની ભાષા જે હતી એના કારણે, એ ભાષાના કારણે ત્યાંના લોકો ઇન્ટેક્ટ હતા. ત્યાં આગળ એક સંપુટ બનેલો હતો. પણ એ બધાની એક ભાષા કોમન થઈ ગઈ એટલે બધાનો આચાર વિચાર, આહાર વિહાર બધું એક સરખો થઈ ગયો. જેથી કરીને સાયન્સનો વિદ્યાર્થી છું, સાયન્સ એવું માને છે કે જો બધાની ઇમ્યુનિટી એક સરખી થઈ જાય તો પછી એક સામાન્ય વાયરસ આવશે ને આખી મેનકાઇન્ડને ખતમ કરી નાખશે. કારણ કે બધાને એક જ સરખો રોગ લાગુ પડે છે. આપને વિનંતી છે, કુદરતે આપણને ડાયવર્સ બનાવ્યા છે, બધાને અલગ અલગ બનાવ્યા છે, ભિન્ન બનાવ્યા છે. આ ભિન્નતાની અંદર જ્યારે રાષ્ટ્રભાષાનું ઉમેરો થાય ત્યારે મને એવું લાગે છે કે આ વસ્તુને વધારે સારી રીતે દ્રઢતાથી આ માનવ જાતને આપણે આગળ લઈ જઈ શકીએ. સંસ્કૃતને પ્રાધાન્ય આપણા સ્વાર્થ માટે આપીએ, નહીં કે આવનારી ભવિષ્યની પેઢી માટે. આજે આપણી પાસે મોકો છે, એને વધાવી લઈએ. અમે તમારી સાથે છીએ. વિષ્ણુભાઈ, અમને આ મોકો આપવા બદલ આભાર. અને આ સંસ્થા આવા દરેક કાર્યક્રમ માટે આપનું સ્વાગત કરે છે. થેન્ક યુ વેરી મચ. धन्यवादाः. अधुना गुजरातराज्यस्य शिक्षणमन्त्रिणः माननीयाः श्री भूपेन्द्र सिंह चुडासमा महोदयः प्रार्थ्यन्ते मुख्य अतिथिरूपेण उद्बोधनं कुर्वन्तु. વિદ્વાનો ભૂલચૂક માફ કરે, મારા પ્રયાસને બિરદાવે. તમે સમજી ગયા. એટલે વિદ્વાનો તો માફ કરે, તમે પણ માફ કરજો. ગુજરાત પ્રાંતસ્ય મહામહિમા રાજ્યપાલા જ્ઞાનપુરુષા ओपी कोहली महोदया, अस्माकं सांस्कृतिक मंत्री महोदया ईश्वर सिंह पटेल महानुभावा, गुजरात विश्वविद्यालयस्य उपकुलपतया हिमांशु पंड्या महोदया, अकादमी इति समवायस्य अध्यक्षा विष्णुभाई पंड्या महोदया, संस्कृत भारत्या संगठन मंत्री हिमांजय पालीवाल महाभागा, उपस्थित संस्कृत संरक्षका अतिथ्य बांधवा, अद्य अहम आनंदम अनुभवामि. મને લાગે બરોબર જાય છે કેમ? અષાઢસ્ય પ્રથમ દિને સંસ્કૃતોત્સવ ઉપસ્થાય ગૌરમ અનુભવામી. તાળી પાડતા રહેજો. મને પોરો ચડે ને જરા. સ્વર્ણિમસ્ય उत्सव प्रसंगे प्रारंभित इदम उत्सव अनुभूति वर्तते. जना संस्कृतस्य महत्वं स्वीकृतम् इति दर्श्यन्ते. राज्य सर्वकारस्य पक्षतः अहं पुनः पुनः धन्यवादा प्रददामि. आनन्दस्य विषय प्रवर्तते यत् प्रसंगे वरिष्ठानां विद्वजनानां सम्मान आयोजित. अयम् अस्माकं ऋण स्वीकार्य अवसर. आजीवन संस्कृत सेवका सम्माननीय इति समाजस्य आवश्यकता, किंतु सर्वकारस्य दायित्वं प्रवर्ते. वयं
जानीम संस्कृते प्रवर्ते भारतस्य अनुत्तमा संस्कृति संस्कृत्या रक्षणाय संस्कृतस्य रक्षणं करणीयं संस्कृतस्य संवर्धन करणीयम् अनेन उत्सवेन समाजाय अयं संदेश प्रेषणीय अद्य आषाढस्य प्रथम दिवस अहं कालिदासं स्मरामि। मेघदूते प्रेषित संदेशे स्मरामि धर्मच्युतजना संस्कृतस्य महत्वं विश्रुतं मन्त तेषा कृते संदेश प्रेषणीय संदेशे राष्ट्रीय संस्कृते अहं हृदयस्य भावेन निवेदयामि यत संस्कृत रक्षणाय अहं कटिबद्ध सर्वकार निश्चितरूपेण संस्कृतस्य समर्थनाय कृतनिश्चयी आगच्छन्तु वयं मिलित्वा रथयात्रां पूर्वसन्ध्यायां संकल्प कुर्मः। पुनः पुनः धन्यवादः। जयतु गुजरातं जयतु भारतं वदतु संस्कृतं जयतु भारतम्। આમાં કંઈ પણ ભૂલ હોય ને તો આ ભાગ્યેશભાઈને પકડજો. તમે એ સમજી ગયા ને? હવે હું તો અંગ્રેજીનો વિદ્યાર્થી છું એટલે એમાં કંઈ ભૂલ હોય તો એમની ભૂલ છે એવું સમજી લેજો. મિત્રો, સંસ્કૃત ભાષાનું મહત્વ સમજીને નરેન્દ્રભાઈએ પહેલી વાર આ રાજ્યની અંદર આ ઉત્સવની શરૂઆત કરી છે. ત્યારથી જ સંસ્કૃત ભાષાનું મહત્વની શરૂઆત થઈ. ભૂતકાળમાં ક્યારેય પણ આ દિશામાં કોઈ વિચારેલું જ નહીં. આની સાથે સાથે સોમનાથ ખાતે કેવા પવિત્ર સ્થાન ઉપર એ યુનિવર્સિટી કદાચ ગુજરાતમાં અન્ય સ્થળે અથવા ગાંધીનગરમાં કરી શક્યા હોત, પણ સોમનાથ જેવા પવિત્ર સ્થાને સંસ્કૃત યુનિવર્સિટીની સ્થાપના પણ આ સરકારે નરેન્દ્રભાઈએ કરી. ત્યારથી લઈને આજ સુધી આખા વિષયને લઈને આ ભાષાનું ખૂબ મહત્ત્વ વધતું રહ્યું છે. વ્યક્તિગત રીતે હું માનું છું કે આ ભાષામાં સંસ્કાર છે. આ ભાષાનો એક પર્ટિક્યુલર યુનિફોર્મ છે. આપણને ખબર પડી જાય કે સંસ્કૃતના વિદ્યાર્થી છે. આ સંસ્કાર સાથે જોડાયેલી ભાષા. હું કેટલી વાર કહેતો હોઉં છું કે બધી ભાષાની માં એટલે સંસ્કૃત. અને સ્વાભાવિક છે, પાલીવાલજીએ કહ્યું, મારા સાથી મંત્રીશ્રીએ કહ્યું કે જ્યારે કોઈ પણ ભાષાને પસંદ કરવામાં આવી ઇન્ફોર્મેશન ટેકનોલોજીમાં, ત્યારે પણ આ સ્થિતિ હોય ત્યારે બીજું પણ એક મહત્વ એ છે કે કોઈ પણ સમાજને લગતી, વ્યક્તિને લગતી કોઈ પણ સમસ્યાનું મૂળ તમારે જોવું હોય, કોઈ અસાધ્ય રોગ, તો એનો ઉપાય ક્યાંય પણ મળે તો કોઈ પણ ભાષામાં નહીં મળે, એ સંસ્કૃત શાસ્ત્રોમાં જ મળશે. એવી રીતે જ્યોતિષ છે, સાહિત્ય, ભાષા, દરેક વિષયનું મૂળ અને સમસ્યાનું કોઈ ઉપાય તો એ સંસ્કૃત ભાષામાં મળે છે. મારે બરોબર 7 વાગે આરતી કરવા જવાનું છે જગન્નાથ મંદિરની, અને હજુ આપણે વિદ્વાન વક્તા આદરણીય સાહેબને સાંભળવાના છે, પણ તમને બધાને મારે ખુશ કરવાના છે આજે. તાળી પહેલાં પાડશો કે પછી પાડશો? જેમ તમે અહીંયા ત્યાં બધી જગ્યાએ મને મુખ્યમંત્રીશ્રીને ગુજરાતી ભાષા કમ્પલસરી, ગુજરાતી ભાષા કમ્પલસરી, એમ તમે મારી પાછળ પડ્યા, હું મુખ્યમંત્રીની પાછળ પડ્યો, એમ પાલીવાલજી મારી પાછળ પડ્યા હતા. એટલે રાજ્ય સરકારે સંસ્કૃત ભાષા વિકાસ બોર્ડની રચના કરવાની
રાજી ને? બસ તારે. બીજું પણ સાથે સાથે મેં આજે ક્યાંય દૈનિક પત્રમાં વાંચ્યું કે કોઈ જગ્યાએ વાંચ્યું કે આપણે શ્રાવણી અમાસથી એક અઠવાડિયાની સંસ્કૃત સપ્તાહની ઉજવણી પણ કરીએ છીએ. એ અત્યાર સુધી થઈ નથી, પણ હવે સમય ઓછો છે, આમ 1.5 મહિનો છે, તો હવે તો બોર્ડ આપ્યું છે એટલે હવે તો મને લાગે છે એક સપ્તાહ દરમિયાન આવા પણ નાના મોટા કાર્યક્રમો દ્વારા આપણે પ્રચાર પ્રસાર લોકભોગ્ય કેવી રીતે આ ભાષાને બનાવી શકાય. તો આ વખતે સમય ઓછો છે એટલે આપણે આ સપ્તાહ ઉજવવાનો પ્રયાસ પણ કરીશું અને કરીશું પણ ખરા. પણ આ 2 જાહેરાત પણ મારે આજના દિવસે માનનીય મુખ્યમંત્રી શ્રી વતી તમને બધાને અવગત કરવાના છે. આટલા સુંદર મજાના કાર્યક્રમમાં મને સાક્ષી બનાવ્યો એટલા માટે હું વિષ્ણુભાઈનો હૃદયપૂર્વકનો આભાર માનું છું. અને બીજો મારો ભાર થોડો હળવો કર્યો એટલે હિમાંશુભાઈનો આભાર માનું છું. છેલ્લા 10 દિવસથી આ બીએડનો પ્રશ્ન મારી પાસે આવેલો. મેં કહ્યું કે પહેલાં શું હતું તો કે 16 ભાગવતમાં આ વ્યવસ્થા હતી. મેં તરત જ એના સંચાલક મંડળમાં પીકે લહેરી છે, મેં એને ફોન કર્યો. મેં કહ્યું તમે બધી વિગત સાથે સોમવારે મારી પાસે આવો, આપણે કંઈક રસ્તો કાઢવો છે. એટલે અહીંયા પણ જ્યારે સંસ્કૃતમાં ભાષણ હું સમજી શક્યો કે તમે બીએડની સમસ્યાની વાત કરી એટલે હું જરા મૂંઝવણમાં હતો કે હવે મારે જવાબ શું આપવો. પણ હું તમારો આભાર માનું છું ભાઈ હિમાંશુભાઈ કે તમે સહજ રીતે કે દરખાસ્ત લાવો ને મંજૂર. આનું નામ ભાજપની સરકાર છે. જયતુ જયતુ. अस्माकं कृते अयम् ऐतिहासिक क्षणः वर्तते. एतस्य क्षणस्य साक्षिणः उपरि पश्यन्तु, सर्वत्र कुत्रचित् अपि स्थलमपि नास्ति. થોડી પણ જગ્યા બેસવા માટે પણ નથી અને આ ક્ષણના સાક્ષી બનવા માટે આટલા લોકો પધાર્યા છે. હજુ આપણે નાટકનો પણ આનંદ માણવાનો છે એટલે અનુરોધ છે આપ એ આનંદ લઈને જજો. અધુના યસ્ય वक्तव्यम अस्माकं कृते सर्वदा प्रेरणास्पदं भवति, येषां मार्गदर्शनं संपूर्ण गुजरात राज्यं प्राप्नोति, तादृशाः अस्य गुजरात राज्यस्य यशस्विनः महामहिमा राज्यपाल श्री ओम प्रकाश कोहलीजी महानुभावाः वर्तन्ते. तान् प्रार्थये अहं स्वीयेन उद्बोधनेन अस्मान् कृतार्थयन्तु, आप्लावयन्तु.